జయ జయ శ్రీ సుదర్శన. ఇది శ్రీ దేవనాయక పంచాశత్ స్టెప్ 3. శ్రీమాన్ వెంకటనాథార్య కవితార్కిక కేసరీ వేదాంతాచార్యవర్యో మే సన్నిధత్తాం సదా హృది. ప్రణతసురకిరీటప్రాంతమందారమాళ విగళితమకరందస్నిగ్ధపాదారవిందః. ప్రణతసురకిరీటప్రాంతమందారమాళ విగళితమకరందస్నిగ్ధపాదారవిందః. ప్రణతసురకిరీటప్రాంతమందారమాళ విగళితమకరందస్నిగ్ధపాదారవిందః. పశుపతివిధిపూజ్యః పద్మపత్రాయతాక్షः ఫణిపతిపురనాథः పాతు మాం దేవనాథः. పశుపతివిధిపూజ్యः పద్మపత్రాయతాక్షः ఫణిపతిపురనాథः పాతు మాం దేవనాథः. పశుపతివిధిపూజ్యः పద్మపత్రాయతాక్షः ఫణిపతిపురనాథः పాతు మాం దేవనాథः. దేవాధినాథ కమలా పృతనేశ పూర్వాం దీప్తాంతరాం వకులభూషణనాథముఖ్యైః. దేవాధినాథ కమలా పృతనేశ పూర్వాం దీప్తాంతరాం వకులభూషణనాథముఖ్యైః. దేవాధినాథ కమలా పృతనేశ పూర్వాం దీప్తాంతరాం వకులభూషణనాథముఖ్యైః. రామానుజప్రభృతిభిः పరిభూషితాగ్రాం గోప్త్రీం జగంతి గురుపంక్తిమహం ప్రపద్యే. రామానుజప్రభృతిభిः పరిభూషితాగ్రాం గోప్త్రీం జగంతి గురుపంక్తిమహం ప్రపద్యే. రామానుజప్రభృతిభిः పరిభూషితాగ్రాం గోప్త్రీం జగంతి గురుపంక్తిమహం ప్రపద్యే. దివ్యే దయాజలనిధౌ దివిషన్నియంతుః తీర్థం నిదర్శితవతస్త్రిజగన్నిషేవ్యం. దివ్యే దయాజలనిధౌ దివిషన్నియంతుః తీర్థం నిదర్శితవతస్త్రిజగన్నిషేవ్యం. దివ్యే దయాజలనిధౌ దివిషన్నియంతుః తీర్థం నిదర్శితవతస్త్రిజగన్నిషేవ్యం. ప్రాచః కవీన్ నిగమసంహితసూనృతోక్తీన్ ప్రాచేతస ప్రభృతికాన్ ప్రణమామ్యభీక్ష్ణం. ప్రాచః కవీన్ నిగమసంహితసూనృతోక్తీన్ ప్రాచేతస ప్రభృతికాన్ ప్రణమామ్యభీక్ష్ణం. ప్రాచః కవీన్ నిగమసంహితసూనృతోక్తీన్ ప్రాచేతస ప్రభృతికాన్ ప్రణమామ్యభీక్ష్ణం. మాతస్త్వమంబురుహవాసిని కించిదేతతే విజ్ఞాప్యతే మయి కురుష్వ తథా ప్రసాదం. మాతస్త్వమంబురుహవాసిని కించిదేతతే విజ్ఞాప్యతే మయి కురుష్వ తథా ప్రసాదం. మాతస్త్వమంబురుహవాసిని కించిదేతతే విజ్ఞాప్యతే మయి కురుష్వ తథా ప్రసాదం. ఆకర్ణయిష్యతి యథా విబుధేశ్వరస్తే ప్రేహ్యానసౌ పృథుకజల్పితవన్ మదుక్తిం. ఆకర్ణయిష్యతి యథా విబుధేశ్వరస్తే ప్రేహ్యానసౌ పృథుకజల్పితవన్ మదుక్తిం. ఆకర్ణయిష్యతి యథా విబుధేశ్వరస్తే ప్రేహ్యానసౌ పృథుకజల్పితవన్ మదుక్తిం. నిర్విష్యమాన విభవం నిగమోత్తమాంగైః స్తోతుం క్షమం మమ చ దేవపతే భవంతం. నిర్విష్యమాన విభవం నిగమోత్తమాంగైః స్తోతుం క్షమం మమ చ దేవపతే భవంతం. నిర్విష్యమాన విభవం నిగమోత్తమాంగైః స్తోతుం క్షమం మమ చ దేవపతే భవంతం. गावः पिबन्तु गणशः कलशाम्बुराशिं तेन तर्णकगणास्तृणमाददानाः। गावः पिबन्तु गणशः कलशाम्बुराशिं तेन तर्णकगणास्तृणमाददानाः। गावः पिबन्तु गणशः कलशाम्बुराशिं तेन तर्णकगणास्तृणमाददानाः। अज्ञातसीमकमनन्तगरुत्मदाद्यैः तन्त्वां समाधिनियतैरपि सामि दृष्टम्। अज्ञातसीमकमनन्तगरुत्मदाद्यैः तन्त्वां समाधिनियतैरपि सामि दृष्टम्। अज्ञातसीमकमनन्तगरुत्मदाद्यैः तन्त्वां समाधिनियतैरपि सामि दृष्टम्। तुष्टूषतो मम मनोरथसिद्धिदायी दासेषु सत्य इति धारय नामधेयम्। तुष्टूषतो मम मनोरथसिद्धिदायी दासेषु सत्य इति धारय नामधेयम्। तुष्टूषतो मम मनोरथसिद्धिदायी दासेषु सत्य इति धारय नामधेयम्। विश्राणयन्मम विशेषविदामनिन्द्याम् अन्तर्वतीं गिरमहीन्द्रपुराधिराज। विश्राणयन्मम विशेषविदामनिन्द्याम् अन्तर्वतीं गिरमहीन्द्रपुराधिराज। विश्राणयन्मम विशेषविदामनिन्द्याम् अन्तर्वतीं गिरमहीन्द्रपुराधिराज। स्तव्यस्तव प्रिय इतीव तपोधनोक्तं स्तोतेति च त्वदभिधानमवन्ध्ययत्वम्। स्तव्यस्तव प्रिय इतीव तपोधनोक्तं स्तोतेति च त्वदभिधानमवन्ध्ययत्वम्। स्तव्यस्तव प्रिय इतीव तपोधनोक्तं स्तोतेति च त्वदभिधानमवन्ध्ययत्वम्। संरक्षणीयममराधिपते त्वयैव दूरं प्रयातमपि दुस्त्यज गाढबन्धम्। संरक्षणीयममराधिपते त्वयैव दूरं प्रयातमपि दुस्त्यज गाढबन्धम्। संरक्षणीयममराधिपते त्वयैव दूरं प्रयातमपि दुस्त्यज गाढबन्धम्। आकृष्टवानसि भवाननुकम्पमानः सूत्रानुबद्धशकुनिक्रमतः स्वयं माम्। आकृष्टवानसि भवाननुकम्पमानः सूत्रानुबद्धशकुनिक्रमतः स्वयं माम्। आकृष्टवानसि भवाननुकम्पमानः सूत्रानुबद्धशकुनिक्रमतः स्वयं माम्। व्यामोहिता विविधभोगमरीचिकाभिः विश्रान्तिमद्य लभते विबुधैकनाथ। व्यामोहिता विविधभोगमरीचिकाभिः विश्रान्तिमद्य लभते विबुधैकनाथ। व्यामोहिता विविधभोगमरीचिकाभिः विश्रान्तिमद्य लभते विबुधैकनाथ। गम्भीरपूर्णमधुरं मम धीर्भवन्तं ग्रीष्मे तटाकमिव शीतमनुप्रविष्टा। गम्भीरपूर्णमधुरं मम धीर्भवन्तं ग्रीष्मे तटाकमिव शीतमनुप्रविष्टा। गम्भीरपूर्णमधुरं मम धीर्भवन्तं ग्रीष्मे तटाकमिव शीतमनुप्रविष्टा। दिव्ये पदे जलनिधौ निगमोत्तमाङ्गे स्वान्ते सतां सवितृमण्डलमध्यभागे। दिव्ये पदे जलनिधौ निगमोत्तमाङ्गे स्वान्ते सतां सवितृमण्डलमध्यभागे। दिव्ये पदे जलनिधौ निगमोत्तमाङ्गे स्वान्ते सतां सवितृमण्डलमध्यभागे। ब्रह्माचले च बहुमानपदे मुनीनां व्यक्तिं तव त्रिदशनाथ वदन्ति नित्याम्। ब्रह्माचले च बहुमानपदे मुनीनां। व्यक्तिं तव त्रिदशनाथ वदन्ति नित्यां। ब्रह्माचले च बहुमानपदे मुनीनां व्यक्तिं तव त्रिदशनाथ वदन्ति नित्यां। तीर्थैर्वृतं वृजिनदुर्गतिनाशनार्हैः शेषक्षमाविहगराजविरिञ्चजुष्टैः। तीर्थैर्वृतं वृजिनदुर्गतिनाशनार्हैः शेषक्षमाविहगराजविरिञ्चजुष्टैः। तीर्थैर्वृतं वृजिनदुर्गतिनाशनार्हैः शेषक्षमाविहगराजविरिञ्चजुष्टैः। नाथ त्वया नतजनस्य भवौषधेन प्रख्यातमौषधगिरिं प्रणमन्ति देवाः। नाथ त्वया नतजनस्य भवौषधेन प्रख्यातमौषधगिरिं प्रणमन्ति देवाः। नाथ त्वया नतजनस्य भवौषधेन प्रख्यातमौषधगिरिं प्रणमन्ति देवाः। स्वाधीनविश्वविभवं भगवन् विशेषात् त्वां देवनायकमुशन्ति परावरज्ञाः। स्वाधीनविश्वविभवं भगवन् विशेषात् त्वां देवनायकमुशन्ति परावरज्ञाः। स्वाधीनविश्वविभवं भगवन् विशेषात् त्वां देवनायकमुशन्ति परावरज्ञाः। प्रायः प्रदर्शयितुमेतदिति प्रतीमः त्वद्भक्तिभूषितधियाम् इह देवभावम्। प्रायः प्रदर्शयितुमेतदिति प्रतीमः त्वद्भक्तिभूषितधियाम् इह देवभावम्। प्रायः प्रदर्शयितुमेतदिति प्रतीमः त्वद्भक्तिभूषितधियाम् इह देवभावम्। तत्त्वानि यानि चिदचित् प्रविभागवन्ति त्रय्यन्तवृद्धगणितानि सितासितानि। तत्त्वानि यानि चिदचित् प्रविभागवन्ति त्रय्यन्तवृद्धगणितानि सितासितानि। तत्त्वानि यानि चिदचित् प्रविभागवन्ति त्रय्यन्तवृद्धगणितानि सितासितानि। दीव्यन्ति तान्यहि पुरन्दरधामनाथ दिव्यास्त्रभूषणतया तव विग्रहेऽस्मिन्। दीव्यन्ति तान्यहि पुरन्दरधामनाथ दिव्यास्त्रभूषणतया तव विग्रहेऽस्मिन्। दीव्यन्ति तान्यहि पुरन्दरधामनाथ दिव्यास्त्रभूषणतया तव विग्रहेऽस्मिन्। भूषायुधैरधिगतं निजकान्तिहेतोः भुक्तं प्रियाभिरनिमेषविलोचनाभिः। भूषायुधैरधिगतं निजकान्तिहेतोः भुक्तं प्रियाभिरनिमेषविलोचनाभिः। भूषायुधैरधिगतं निजकान्तिहेतोः भुक्तं प्रियाभिरनिमेषविलोचनाभिः। प्रत्यङ्गपूर्णसुषमा सुभगं वपुस्ते दृष्ट्वा दृशौ विबुधनाथ न तृप्यतो मे। प्रत्यङ्गपूर्णसुषमा सुभगं वपुस्ते दृष्ट्वा दृशौ विबुधनाथ न तृप्यतो मे। प्रत्यङ्गपूर्णसुषमा सुभगं वपुस्ते दृष्ट्वा दृशौ विबुधनाथ न तृप्यतो मे। वेदेषु निर्जरपते निखिलेष्वधीतं व्यासादिभिर्बहुमतं तव सूक्तमग्र्यम्। वेदेषु निर्जरपते निखिलेष्वधीतं व्यासादिभिर्बहुमतं तव सूक्तमग्र्यम्। वेदेषु निर्जरपते निखिलेष्वधीतं व्यासादिभिर्बहुमतं तव सूक्तमग्र्यम्। अङ्गान्यमूनि भवतः सुभगान्यधीते विश्वं विभो जनितवन्ति विरिञ्च पूर्वम्। अङ्गान्यमूनि भवतः सुभगान्यधीते विश्वं विभो जनितवन्ति विरिञ्च पूर्वम्। अङ्गान्यमूनि भवतः सुभगान्यधीते विश्वं विभो जनितवन्ति विरिञ्च पूर्वम्। देवेश्वरत्वमिह दर्शयितुं क्षमस्ते। नाथ त्वयापि शिरसा विधृतः किरीटः। देवेश्वर त्वमिह दर्शयितुं क्षमस्ते नाथ त्वयापि शिरसा विधृतः किरीटः। देवेश्वर त्वमिह दर्शयितुं क्षमस्ते नाथ त्वयापि शिरसा विधृतः किरीटः। एकीकृतद्युमनिबिम्बसहस्रदीप्तिः निर्मूलयन्मनसि मे निबिडं तमिस्रम्। एकीकृतद्युमनिबिम्बसहस्रदीप्तिः निर्मूलयन्मनसि मे निबिडं तमिस्रम्। एकीकृतद्युमनिबिम्बसहस्रदीप्तिः निर्मूलयन्मनसि मे निबिडं तमिस्रम्। मुग्धस्मितामृतशुभेन मुखेन्दुना ते सङ्गम्य संसरणसञ्ज्वरशान्तयेनः। मुग्धस्मितामृतशुभेन मुखेन्दुना ते सङ्गम्य संसरणसञ्ज्वरशान्तयेनः। मुग्धस्मितामृतशुभेन मुखेन्दुना ते सङ्गम्य संसरणसञ्ज्वरशान्तयेनः। सम्पद्यते विबुधनाथ समाधियोग्या शर्वर्यसौ कुटिलकुन्तलकान्तिरूपा। सम्पद्यते विबुधनाथ समाधियोग्या शर्वर्यसौ कुटिलकुन्तलकान्तिरूपा। सम्पद्यते विबुधनाथ समाधियोग्या शर्वर्यसौ कुटिलकुन्तलकान्तिरूपा। बिम्बाधरं विकचपङ्कजलोचनं ते लम्बालकं ललितकुण्डलदर्शनीयम्। बिम्बाधरं विकचपङ्कजलोचनं ते लम्बालकं ललितकुण्डलदर्शनीयम्। बिम्बाधरं विकचपङ्कजलोचनं ते लम्बालकं ललितकुण्डलदर्शनीयम्। कान्तं मुखं कनककैतककर्णपूरं स्वान्तं विभूषयति देवपते मदीयम्। कान्तं मुखं कनककैतककर्णपूरं स्वान्तं विभूषयति देवपते मदीयम्। कान्तं मुखं कनककैतककर्णपूरं स्वान्तं विभूषयति देवपते मदीयम्। लब्धातिथौ क्वचिदियं रजनीकरेण लक्ष्मी स्थिरा सुरपते भवतो ललाटे। लब्धातिथौ क्वचिदियं रजनीकरेण लक्ष्मी स्थिरा सुरपते भवतो ललाटे। लब्धातिथौ क्वचिदियं रजनीकरेण लक्ष्मी स्थिरा सुरपते भवतो ललाटे। यत्स्वेदबिन्दुकणिकोद्गतबुद्बुदान्तः त्र्यक्षः पुरा स पुरुषो जनिशूलपाणिः। यत्स्वेदबिन्दुकणिकोद्गतबुद्बुदान्तः त्र्यक्षः पुरा स पुरुषो जनिशूलपाणिः। यत्स्वेदबिन्दुकणिकोद्गतबुद्बुदान्तः त्र्यक्षः पुरा स पुरुषो जनिशूलपाणिः। लावण्यवर्षिणि ललाटतटे घनाभे बिभ्रत्तटिद्गुणविशेषमिवोर्ध्वपुण्ड्रम्। लावण्यवर्षिणि ललाटतटे घनाभे बिभ्रत्तटिद्गुणविशेषमिवोर्ध्वपुण्ड्रम्। लावण्यवर्षिणि ललाटतटे घनाभे बिभ्रत्तटिद्गुणविशेषमिवोर्ध्वपुण्ड्रम्। विश्वस्य निर्जरपते तमसावृतस्य मन्ये विभावयसि माङ्गलिकप्रदीपम्। विश्वस्य निर्जरपते तमसावृतस्य मन्ये विभावयसि माङ्गलिकप्रदीपम्। विश्वस्य निर्जरपते तमसावृतस्य मन्ये विभावयसि माङ्गलिकप्रदीपम्। आहुश्रुतिं विबुधनायकतावकीनाम् आशागणप्रसवहेतुमधीतवेदाः। आहुश्रुतिं विबुधनायकतावकीनाम् आशागणप्रसवहेतुमधीतवेदाः। आहुश्रुतिं विबुधनायकतावकीनाम् आशागणप्रसवहेतुमधीतवेदाः। आकर्णिते तदीयमार्तरवे प्रजानाम् आशाः प्रसादयितुमादिशति स्वयं त्वाम्। आकर्णिते तदीयमार्तरवे प्रजानाम् आशाः प्रसादयितुमादिशति स्वयं त्वाम् आकर्णिते तदीयमार्तरवे प्रजानाम् आशाः प्रसादयितुमादिशति स्वयं त्वाम्। कन्दर्पलाञ्छनतनुस्तु दशैकनाथ कान्तिप्रवाहरुचिरे तव कर्णपाशे। कन्दर्पलाञ्छनतनुस्तु दशैकनाथ कान्तिप्रवाहरुचिरे तव कर्णपाशे। कन्दर्पलाञ्छनतनुस्तु दशैकनाथ कान्तिप्रवाहरुचिरे तव कर्णपाशे। पुष्यत्यसौ प्रतिमुखस्थितिदर्शनीया भूषामयी मकरिका विविधान् विहारान्। पुष्यत्यसौ प्रतिमुखस्थितिदर्शनीया भूषामयी मकरिका विविधान् विहारान्। पुष्यत्यसौ प्रतिमुखस्थितिदर्शनीया भूषामयी मकरिका विविधान् विहारान्। नेतुं सरोजवसतिर्निजमाधिराज्यं नित्यं निशामयति देवपते भ्रुवौ ते। नेतुं सरोजवसतिर्निजमाधिराज्यं नित्यं निशामयति देवपते भ्रुवौ ते। नेतुं सरोजवसतिर्निजमाधिराज्यं नित्यं निशामयति देवपते भ्रुवौ ते। एवं न चेदखिलजन्तुविमोहनार्हा किं मातृका भवति कामशरासनस्य। एवं न चेदखिलजन्तुविमोहनार्हा किं मातृका भवति कामशरासनस्य। एवं न चेदखिलजन्तुविमोहनार्हा किं मातृका भवति कामशरासनस्य। आलक्ष्य सत्त्वमतिवेलदयोत्तरङ्गम् अभ्यर्थिनामभिमतप्रतिपादनार्हम्। आलक्ष्य सत्त्वमतिवेलदयोत्तरङ्गम् अभ्यर्थिनामभिमतप्रतिपादनार्हम्। आलक्ष्य सत्त्वमतिवेलदयोत्तरङ्गम् अभ्यर्थिनामभिमतप्रतिपादनार्हम्। स्निग्धायतं प्रथिमशालिसुपर्वनाथ दुग्धाम्बुधेरनुकरोति विलोचनं ते। स्निग्धायतं प्रथिमशालिसुपर्वनाथ दुग्धाम्बुधेरनुकरोति विलोचनं ते। स्निग्धायतं प्रथिमशालिसुपर्वनाथ दुग्धाम्बुधेरनुकरोति विलोचनं ते। विश्वाभिरक्षणविहारकृतक्षणैस्ते वैमानिकाधिपविडम्बितमुग्धपद्मैः। विश्वाभिरक्षणविहारकृतक्षणैस्ते वैमानिकाधिपविडम्बितमुग्धपद्मैः। विश्वाभिरक्षणविहारकृतक्षणैस्ते वैमानिकाधिपविडम्बितमुग्धपद्मैः। आमोदवाहिभिरनामयवाक्यगर्भैः आर्द्रीभवाम्यमृतवर्षनिभैरपाङ्गैः। आमोदवाहिभिरनामयवाक्यगर्भैः आर्द्रीभवाम्यमृतवर्षनिभैरपाङ्गैः। आमोदवाहिभिरनामयवाक्यगर्भैः आर्द्रीभवाम्यमृतवर्षनिभैरपाङ्गैः। नित्योदितैर्निगमनिःश्वसितैस्तवैषा नासानभश्चरपते नयनाब्धिसेतुः। नित्योदितैर्निगमनिःश्वसितैस्तवैषा नासानभश्चरपते नयनाब्धिसेतुः। नित्योदितैर्निगमनिःश्वसितैस्तवैषा नासानभश्चरपते नयनाब्धिसेतुः। आम्रेडितप्रियतमा मुखपद्मगन्धैः आश्वासिनी भवति सम्प्रति मुह्यतो मे। आम्रेडितप्रियतमा मुखपद्मगन्धैः आश्वासिनी भवति सम्प्रति मुह्यतो मे। आम्रेडितप्रियतमा मुखपद्मगन्धैः आश्वासिनी भवति सम्प्रति मुह्यतो मे। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। वादिद्विपशिरोभङ्गपञ्चाननपराक्रमः। श्रीमान् वेङ्कटनाथार्यश्चिरं विजयतां भुवि। श्रीमते निगमान्त महादेशिकाय नमः।